गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभां तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलं। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता मायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलं पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभां तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलं। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव। चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायेव नन्ता माया प्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलां पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वां शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलं। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता माया प्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलां पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वां शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलम्। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजाननं नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता मायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलं पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलम्। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजाननं नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता मायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलां पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभां तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलं। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्तामायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलां पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभां तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो। रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलम्। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता मायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलं पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टावविविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलम्। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता मायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते। एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलां पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वां शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच। मदासुरः प्रणम्यादौ परशुं यमसन्निभां तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच। नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलं। नमस्ते एकदन्ताय माया मायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता माया प्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलां पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वां शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच। मदासुरः प्रणम्यादौ परशुं यमसन्निभां तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच। नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं। रक्ष मां भयभीतं वै शरणागतवत्सलम्। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता मायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलां पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलं। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्ता मायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलं पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदन्तस्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात् तारयस्व च। गृत्समद उवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैर्वाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुर उवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यद्वीर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपस्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेगं सहने देहधारकः। अतस्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सलं। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मूषकारूढरूपाय मूषकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाविशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजाननं नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव नन्तामायाप्रचालकः भक्तानन्दप्रदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। योगाकारस्वरूपाय एकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामयस्तत्र मस्तकस्ते नमो नमः। माया सत्ताविहीनस्त्वं तयोर्योगधरस्तथा कस्त्वां स्तोतुं समर्थः स्यादस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सलं पुनः पुनः सिद्धिबुद्धिं पते तुभ्यं नमो नमः। रक्ष मामेकदा।